श्री आदित्यहृदयं ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टमभ्यागतो रणम् उपागम्य ब्रवीद्रामामगत्स्यो भगवान् ऋषिः अगत्स्य उवाच राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्सा समरे विजेष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यम् अक्षयं परमं शुभं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुज्झन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः ये च ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः महेन्द्रोदनदः कालो यमः सोमो ह्यः पाम्पतिः पितरो वसवः साध्या ह्यश्विनो मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः कः पूषा गभस्तिमान् सुवर्णसदृशो भानु सर्वरेतादिवाकरः हरिदश्वा सहस्राक्षी सप्तसप्तिर्मरीचिमान् तिमिरोर्मदनः शम्भो स्रष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितिपुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमोभेदी रुग्यजुस्सामसारगः घनवृष्टिरपां मित्रो विन्ध्यवीदिप्लवङ्गमः आतपीमण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विश्वो महातेज रक्तसर्वभवोद्भवः नक्षत्रग्रहताराणामतिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमे गिरये पश्चिमायद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानच्युतेशाय सूर्याय आदित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिविघ्नाय ऋषये लोकसाक्षिणे नाशायत्तेष वैभूतं तथैव सृजति प्रभुः पायत्येषा तपत्येषा परत्येषा गभस्तिभिः एव सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रञ्च फलं चैवाग्निहोत्रिणां वेदाक्षत्रकृतैश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एवमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् स्नावसीदति राघव पूजयास्तैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजेष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तथागत्यो जगमच यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवप्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्या शुचिर्भूत्वा धानुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य त्रुतोऽभवत् अथ रविरवदनिरीक्ष्य राममुदितमनः परमं प्रहृष्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमज्जगतो वचस्त्वरेति।